भोजातिभक्तः प्रथमो देवाभृगम् अहिङ्गत सर्वाग्नवजम्बयन्तर्वाजयाटान्यः असौ विश्रामो आरुणदुःप्रष्मङ्गलः हे चेमागं पुत्रोऽपितो दक्षः रथः सारसो वैशाखं वीडयेमहे असव्यावसर्पतिनीलग्रीवो विलोहितः उदयन्मुगोपान् अदुषण्णदुषण्णदुर्हार्यः उदयनं विश्वभूतानि सदृश्यमणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षारमीडुषे अदो ये अत्वदत्वारहं देव्योऽग्रं नमः प्रमुच्चे वरस्तोपयो राजयोज्यः याचते अस्तशोपरातवोपहान् अवदस्मादुसुखं सहस्राक्षाचिदोषितेः निशीरशिल्यानामगवोशिवोरस्सु मनोपवहान् विज्जन्तनगपर्तुनाविशल्यं पानभोगमुदोहान् अनेशन्नशेषन्नान् आभूरशङ्गितेः याते एड्मुष्टमे अस्ते भूते दुर्होन् तयास्मान्मश्रुतस्तान् मनुष्यारूजहान् नमस्ते अस्वायुधायानारदायुष्टमे उपामुदादरहो बहव्यादवदे तन्मरहें परिदे तन्मरहें एतिरस्मारुदशतहान् अतोस्तवारें अस्मृदेहितम् ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय श्रीनीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ओम नमो हिरण्यबाहवे देनान्ये ईशान्यपतये नमो नमो वृक्षेभ्यर्गेशेभ्यो पशूनां पतये नमो नमो अस्सिंगराय दिशीमते पतीनां पतये नमो नमो बब्लुषाय निव्यादिनः